श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यथाग्निर्गाहिका शक्ति कृष्णे स्थिता हिया सर्वविद्या स्वरूपाद्दां शारदां प्रणम्य। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञानघन प्रत्यगर्तो ब्रह्मैवाहमस्मि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। अनेक विशेषण प्रतिषेधात् प्रतिषेध प्रयासात् अस्तित्वं तावदक्षरस्य उपगमितं श्रुत्या तथापि लोकबुद्धिमपेक्ष्य आशङ्क्यते। यतः अतः अस्तित्वाय अनुमान प्रमाणं वा अस्तित्वायां वा तत् किमस्ति पंक्तिः अस्तित्वाय अस्तित्वाय यतः अस्तित्वाय अनुमान प्रमाणम् उपन्यस्यति। एतस्य वा अक्षरस्य यदेतत् अधिगतम् अक्षरं सर्वान्तरं साक्षात् परोक्षात् ब्रह्म य आत्माशनायादिधर्मातीतः एतस्य अक्षरस्य एतस्य वै अक्षरस्य प्रशासने। यथा राज्ञः प्रशासने राज्यम् अस्फुटितं नियतं वर्तते एवम् एतस्य अक्षरस्य प्रशासने हे गार्गी सूर्याचन्द्रमसौ सूर्याचन्द्रमा सूर्यश्च चन्द्रमांश्च अनेक विशेषण प्रतिषेध प्रयासात् अस्तित्वं तावत् अक्षरस्य उपगमितं श्रुत्या तथापि लोकबुद्धिमपेक्ष्य आशङ्क्यते। यतः अनेक विशेषण प्रतिषेध प्रयासादेव उक्तं खलु नेहन नास्ति किञ्चन इत्यनेन इह नास्ति इह किञ्चित् नास्ति इत्यनेन यत्र किमपि नास्ति तदेकम् अवशिष्यते इति वक्तव्यमेव। अत्र किमपि नास्ति अत्र किमपि नास्ति अत्र किमपि नास्ति अत्र किमपि नास्ति इत्युक्तौ अत्र इति किमुच्यते खलु तदेकं स्यादेव तदा एव खलु अत्र किमपि नास्ति अत्र इह नास्ति इति वक्तुं शक्यते इति कृत्वा विशेषणप्रतिषेधप्रयासात् अस्तित्वं तावत् अक्षरस्य उपगमितं श्रुत्या तथापि लोकबुद्धिमपेक्ष्य आशङ्क्यते। कुतः यतः अतः अस्तित्वायाः अनुमानप्रमाणम् उपन्यस्यति। एतस्य वा अक्षरस्य यदेतदधिगतम् अक्षरं सर्वान्तरं साक्षात् परोक्षात् ब्रह्म य आत्माशनायादिधर्मातीतः एतस्य वै अक्षरस्य प्रशासने। यथा राज्ञः प्रशासने राज्यम् अस्फुटितं नियतं वर्तते एवमेव सम्यक् खलु निषेधमुखेन निषेधते स्थौल्यादिविशेष। वस्तुतः इदं पश्यन्तु श्रुतिः अक्षरपदार्थः यः वर्तते सः औपनिषदम् आगममात्र प्रतिपाद्यत्वम् अनुमानप्रमाणेन कथम् इत्युक्तौ केवलम् अनुग्रहबुद्ध्या। वस्तुतः इदं जानाति आगमम् अक्षरस्वरूपं यावत् आगममात्रेणैव ज्ञायते परन्तु लोकबुद्धिमनुसृत्य तत्र युक्त्या किञ्चित् लाजिक् उच्यते चेत् झटिति गृह्णन्ति इत्यभिप्रायेण एवम् उच्यते चेत् पर्याप्तम्। इदानीं सूत्रविषये सूत्रं स्वीकृतं सूत्रस्यापि अधस्तात् आकाशं वर्तते आकाशस्यापि ओतप्रोत आकाशोऽपि कुत्र ओतप्रोतभावेन वर्तते इति पृष्टे अक्षरम् इत्युक्तम्। सूत्रस्य विवरणं कृतं वा
आकाशस्य विवरणं कृतं वा न कृतम् अक्षरस्य विवरणं किमर्थं कर्तव्यम् उपदेशेनैव ज्ञायते खलु सूत्रं यथा उपदेशेन गृहीतं तस्यापि आन्तरम् आकाशम् उपदेशेनैव यथा गृहीतं तथा अक्षरमपि गृह्णीमः तथा नास्ति सम्यक् वस्तुतः तत् आगमेनैव श्रुत्यैव ज्ञातव्यमस्ति चेदपि तत्र लोकबुद्ध्या अनुग्रहबुद्ध्या च युक्तिः तत्र उच्यते चेत् इतोपि सः अक्षरविषयः झटिति बुद्धौ गच्छति इति अत्यन्तं दयाबुद्ध्या श्रुतिः आगम तत्र अनुमानप्रमाणमपि उपन्यसति कुत्र अक्षरविषये आकाशविषये तु एतादृश अनुमानप्रमाणं नोपन्यस्तं कुतः तत्र श्रुतेः तात्पर्यं नास्ति अवगतः भेदः गृहीतो वा यदेतदधिगतम् अक्षरं सर्वान्तरं साक्षादपरोक्षात् आत्माशनायादि धर्मातीतः एतस्य वै अक्षरस्य प्रशासने यथा राज्ञः प्रशासने राज्ञम् अस्फुटितं नियतं च वर्तते एवमेतस्य अक्षरस्य प्रशासने हे गार्गी सूर्याचन्द्रमसौ सूर्यश्च चन्द्रमांश्च सूर्याचन्द्रमसौ अहोरात्रयोः लोकप्रदीपौ तादर्थ्येन प्रशासित्रा तन्निर्वर्त्यमान लोक प्रयोजन विज्ञानवता निर्मितौ विधृतौ च स्यात् किञ्चित् कश्चन विशेषः उक्तः सूर्याचन्द्रमसौ नाम अहोरात्रयोः लोकप्रदीपो इदमेव खलु लोकस्य प्रदीपो अहोरात्रयोः सूर्याचन्द्रमसौ कीदृशौ लोकोऽयम् अस्ति अहोरात्रयोः लोकप्रदीपौ तादर्थ्ये इदानीं पश्यन्तु इदानीम् एका शङ्का कर्तव्या एतस्य वा अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः मम पुरतः मम राजा वर्तते राजा सिंहासने उपविशति सिंहासने उपविश्य इदं कुरु तत् कुरु इति आदिशति इदं प्रशासनं मया एतावत्पर्यन्तं राज्ञः प्रशासनं नाम इदमेव मया अनुभूतम् इदानीम् अक्षरं प्रशासनं करोति इत्युक्तौ अक्षरस्यापि एकं सिंहासने तस्य उपवेशः उपवेशानन्तरं हे सूर्य इदं कार्यं कुरु गच्छ षड्वादनं गतम् एवं गच्छ इति वदति वा प्रशासनं नाम न तदा अत्र प्रशासनं नाम किं सूर्यः अथवा चन्द्रमाः यौ वर्तेते तयोः तादात्म्यमापन्नः अधिष्ठानं खलु तयोः तादात्म्येन तादर्थ्येन प्रशासित्रा तन्निर्वर्त्यमान लोकप्रयोजन विज्ञानवता निर्मितौ विधृतौ स्यात् सूर्याचन्द्रमसौ अहोरात्रयोः लोक तादर्थ्येन प्रशासित्रा तन्निर्वर्त्यमान लोकप्रयोजन विज्ञानवता निर्मितौ इदं मुख्यं कथं नियन्तृत्वं तस्य एतादृशं नियन्तृत्वं तादर्थ्येन प्रशासित्रा तन्निर्वर्त्यमान लोकप्रयोजन विज्ञानवता इदानीं सूर्येण इदं कार्यं कर्तव्यं चन्द्रेण इदं कार्यं कर्तव्यं चन्द्रेण इदमेव कार्यं कर्तव्यम् इति विज्ञानं तस्य वर्तते खलु इदानीं तादृशेव खलु नियन्ता भवति यः नियम्येन किं कर्तव्यम् इति यस्य परिज्ञानं वर्तते स एव नियन्ता नियम्यः किं करोति इति नियमः नियन्ता न जानाति चेत् सः किं नियमयति अतः तन्निर्वर्त्यमानं यौ ताभ्याम् उभाभ्यां निर्वर्त्यमानं यद् लोकप्रयोजनं वर्तते तादृश लोकप्रयोजनरूप विज्ञानं यस्य परमात्मनः वर्तते तदा एव खलु तादृश विज्ञानवता अक्षरेण निर्मितौ विधृतौ अत्र निर्माणं नाम किं विधृतौ सूर्याचन्द्रमतयोः विधृतिः नाम तौ चलं तिष्ठतः अचलं तिष्ठतः चलेव सूर्यस्य प्रपञ्चस्य जगतः धृतिर्भवति स्थितिर्भवति स्थितिकारणमित्यर्थः तादर्थ्येन लोकप्रदीपौ तादर्थ्येन प्रशासित्रा अक्षरेण तदर्थमेव सूर्यः एतदर्थमेव चन्द्रः एतदर्थमेव खलु चन्द्रस्य कार्यं सूर्यः कदापि न करोति सूर्यस्य कार्यं चन्द्रः कदापि न करोति तादर्थ्येन प्रशासित्रा तन्निर्वर्त्यमान लोकप्रयोजन विज्ञानवता निर्मितौ विधृतौ स्यात्
సాధారణ సర్వప్రాణి ప్రకాశోపకారకత్వాద్ లౌకిక ప్రదీపవత్ తస్మాద్ అస్తి తద్ ఏన విధృతౌ ఈశ్వరౌ స్వతంత్రౌ నిర్మితౌ తిష్టతః నియత దేశకాల నిమిత్తోదయాస్తమయ వృద్ధిక్షయాభ్యాం చ వర్తేతే తదస్త్యేవ. అన్యథా సూర్యః కిమర్థం షడ్వాదనే ఆగచ్చతి? సూర్యః స్వతంత్రः. అనిరుద్ధస్య వా కృష్ణేందుస్య దశనిమేషం స్వాతంత్ర్యం దీయతాం. కిం కుర్వంతి? ప్రథమం అద్యతనం పాఠం త్యజంతి. స్వాతంత్ర్య కిం కుర్వంతి? పఠనం యథా విస్మర్తవ్యం, పఠనం యథా నాశనీయం తత్సర్వం కుర్వంతి. परंतु सूर्यस्य स्वातन्त्र्यम् अस्ति चेदपि सूर्यः एकस्मिन् दिनेपि आगन्तुं न त्यजति भोः, प्रतिनित्यम् आगच्छति. येन विधृतौ, येन अक्षरेण विधृतौ स्वतन्त्रौ तौ, वस्तुतः अस्मदपेक्षया स्वतन्त्रौ सूर्यचन्द्रमसौ, तथापि निर्मितौ तिष्ठतः. निर्मितौ तिष्ठतः इत्यस्य विवरणं नियत देश काल निमित्तोदय निमित्त उदयास्तमय वृद्धिक्षयाभ्यां च वर्तेते. तेषां देशः नियतः, तेषां कालः नियतः, तेषां निमित्तं नियतं, तेषाम् उदयः नियतं, तेषाम् अस्तमयो नियतं, तेषां वृद्धिः नियतं, तेषां क्षयश्च नियतम्. इदं कथं नियतं कर्म कुर्वन्ति? पठन्तु. एतस्य वा अक्षरस्य यदि तस्मादस्ति येन विधृतौ ईश्वरौ स्वतन्त्रो निर्मितौ तिष्ठतः नियत देशकाल निमित्तोदय नियत देशकाल निमित्त उदय अस्तमय वृद्धिक्षयाभ्यां च वर्तेते. तदस्त्येव एतयोः प्रशासितृ अक्षरं प्रदीपकर्तृविधायितृवत्. एतस्य वा अक्षरस्य प्रशासने गार्गी द्यावापृथिव्यौ यौश्च पृथिवी च सावयवत्वात् स्फुटनस्वभावे अपि सत्यौ गुरुत्वात् पतनस्वभावे संयुक्तत्वात् वियोगस्वभावे चेतनवत् अभिमानि देवताधिष्ठानत्वात् स्वतन्त्रे अपि एतस्य अक्षरस्य प्रशासने वर्तेते विधृते तिष्ठतः. द्यावापृथिव्योरपि प्रशासितृ अयम् इदमक्षरम्. कीदृशम्? द्यौश्च पृथिवी च पृथिवी सावयवः, अत एव स्फुटनस्वभावः. कदापि स्फोटनं सम्भवितुमर्हति, अवयवस्फोटो भवति खलु. विस्फोटनं कस्य भवति? यस्य अवयवाः सन्ति अवयवानां खलु विस्फोटनं. सावयवत्वात् विस्फोटनस्वभावः. परन्तु विस्फोटनं न जायते, न जायते. अपि सत्यौ अक्षरस्य विस्फोटन स्वभावः द्यावापृथिव्योः अपि द्यावापृथिव्योः गुरुत्वं वर्तते. गुरुत्वम् अस्ति चेत् पतन्ति, परन्तु गुरुत्वात् पतनस्वभावे द्यावापृथिव्योः संयुक्तौ तिष्ठतः. उपरि द्यावा वर्तते, नीचे पृथिवी वर्तते, संयुक्तौ एव यौ संयुक्तौ तयोः कदाचित् वियोगोऽपि भवितुमर्हति. क्षणिको वा शाश्वतिको वा वियोगोऽपि भवितुमर्हति. वियोगस्वभावे चेतनवत् अभिमानि देवताधिष्ठितत्वात् तत्रापि पृथिवी अभिमानिनी देवता वर्तते. द्यावा आकाशेऽपि अंतरिक्षाभिमानिनी वर्तते. अतः स्वातन्त्र्यं च वर्तते. एवं वर्तते चेदपि अस्यापि प्रशासितुं किञ्चित् वर्तते. एतस्य अक्षरस्य प्रशासने वर्तेते. स्फुटनस्वभावेऽपि सत्यौ गुरुत्वात् पतनस्वभावे संयुक्तत्वात् वियोगस्वभावे चेतनवत् अभिमानि देवताधिष्ठितत्वात् स्वतन्त्रे अपि एतस्य अक्षरस्य प्रशासने वर्तेते विधृते तिष्ठतः. एतस्यक्षरं सर्वव्यवस्थानहेतुः. एतद्धि अक्षरं सर्वव्यवस्था अल्टिमेट्. तद्धि परमं धाम, तद्विष्णो पदं परमं धाम. व्यवस्था सर्वव्यवस्था हेतुः सर्वमर्यादा विधरणम्. अतो न अस्य अक्षरस्य प्रशासनं द्यावा पृथिव्यौ अतिक्रामतः. तस्मात् सिद्धं
सिद्धमस्ति अस्य अस्तित्वम् अक्षरस्य अव्यभिचारि तल्लिङ्गं यद्यावा पृथिव्यो नियते वर्तेते चेतनात्वं प्रशासिताः असंसारिणमन्तरेण नैतद्युक्तम् अनेन किं विवक्षितम् इदमेव विवक्षितम् द्यावा इति अन्तरिक्षम् उपरि एव वर्तते पृथिवी नीचैरेव वर्तते अनयोः सावयवत्वात् स्फुटनस्वभावो वर्तते स्फुटनस्वभावोऽपि न स्फुटति गुरुत्वात् पतनस्वभावेऽपि न पतति संयुक्तत्वात् वियोगस्वभावेऽपि न वियोगमापद्यते इदं केन कारणेन किन्तु कस्यचित् नियन्ता तस्य पृष्ठे वर्तते स नियन्ता एव इदं सर्वं एतद्यक्षरं सर्वव्यवस्था सेतुः सर्वमर्यादा विधरणम् अतो नास्ति अक्षरस्य प्रशासनं यावा पृथिव्यो अतिक्रामतः तस्मात् सिद्धमस्य अस्तित्वम् अक्षरस्य अव्यभिचारे तल्लिङ्गं यद्यावा पृथिव्यो नियते वर्तेते चेतनावन्तं प्रशासितं असंसारितम् येन रुद्रा पृथ्वी च दृढे इति मन्त्रवर्तते मन्त्रान्तरमपि इममेव अर्थं दृढयति इत्यर्थः एतस्यक्षरस्य प्रशासने गार्गी निमेषा पूर्ता इत्येते कालावयवा सर्वस्य अतीत अनागत वर्तमानस्य जनिमतः कलयितारः यथा लोके प्रभुना नीयतो गणकः सर्वमायां सर्वमायव्ययं च प्रमत्तो गणयति तथा स्थानीयः यथा लोके प्रभुना नियतो गणकः सर्वम् आयव्ययं च अप्रमत्तो गणयति पश्यतु एतस्य अक्षरस्य प्रशासने कारके आजातेत् सम्यक् तिष्ठति तस्य आयः व्ययः इत्यादिकं यः गणयति तत्र वञ्चनादिकं न करोति प्रभुश्चेत् सम्यक् नास्ति आयव्ययेषु गणकाः इतस्ततः कुर्वन्ति तदर्थं श्रूयते महोदय कालावयवाः अनागत वर्तमानस्य जनिमतः कलयितारः कालः नाम खलु काले कालवशादेव कलनं करोति इति कालः अतीतस्य अनागतस्य वर्तमानस्य कलयितारः जनिमतः वस्तुनः कलयितारः यदा लोके प्रभुना नियतः गणकः अत्र कश्चन व्याख्यानं पश्यतु कश्चन विशेषः कोऽपि विशेषः इदं प्रायः अस्माकं लैट् इत्यंशः तु उपरि एव खलु भवति परमात्मा अपि सर्वस्यापि प्रपञ्चस्य लैट् कुत्र स्थापितवान् सूर्यचन्द्रमसरूपम् उपरि एव स्थापितवान् उपरि नियतं स्थापितवान् सूर्यस्य अस्माकं पुरतः तस्य स्वातन्त्र्यं नास्ति नाम अहम् उपरि स्थापयामि चेदपि नीचैरागच्छामि परन्तु सूर्यस्य चेतनस्य तथा स्वातन्त्र्यमस्ति अतः नीचैः आगन्तुं प्रभवति अहम् उपरि न भवामि अद्य अग्रतः गच्छामि प्रभवति परन्तु न वदति कुतः तस्य प्रशासनं तादृशम् पश्यतु निमेषः मुहूर्तम् अहोरात्रः अर्धमासः पक्षः ऋतवः संवत्सरः कालावयवः नाम एते निमेषः पक्षः ऋतवः संवत्सरः विशेषः यदा कालावयवाः सर्वस्य अतीत अनागत वर्तमानस्य जनिमतः कलयितारः कालावयवः एते यथा लोके प्रभुना नियतः गणकः स्थापितो गणकः सर्वम् आयव्ययं च अप्रमत्तो गणयति तथा प्रभुस्थानीयः येषां कालावयवानां नियन्ता तथा प्राच्यः प्रागञ्जनाः पूर्वदिक्गमनाः नद्यः स्यन्दन्ते पूर्वदिक्गमनाः नद्यः गङ्गावयः स्यन्दन्ते प्रागञ्जनाः पूर्वदिक्गमनाः नद्यः स्यन्दन्ते भवन्ति श्वेतेभ्यः हिमवदादिभ्यः पर्वतेभ्यः गिरिभ्यः गङ्गादिनद्यः ताश्च यथा प्रवर्तिताः एव नियताः प्रवर्तन्ते नान्यथा अपि प्रवर्तयितुं सहन्ते अद्य अहं मम नदी अत्यन्तं गङ्गा सर्वेषां पापहरिणी गङ्गा पापहरणसामर्थ्यं यस्याः वर्तते तस्याः उपरि सामर्थ्यं नास्ति वा
सामर्थ्यमस्ति। अस्ति चेदपि न गच्छति। जलं तु चेरेव गच्छति, उपरि कदापि न गच्छति। न गच्छति। तदेव आमाम्। गङ्गादिनद्यः ताश्च यथा प्रवर्तिताः एव नियताः प्रवर्तते, यथा अस्माभिः द्वारं क्रियते तथैव गच्छन्ति। नान्यथा प्रवर्तितुम् उत्सहन्ति, तदेतत् लिङ्गं प्रशास्तुः प्रतीच्यः दिशम् अञ्चन्ति सिद्धवाद्याः अन्याश्च यां यां दिशम् अनुप्रवृत्ताः तां तां व्यभिचरन्ति तच्च लिङ्गम्। किञ्च ततः हिरण्यादि यच्छतः स्वात्मवीराः प्रमाणज्ञाः अपि मनुष्याः शंसन्ति। तत्र यच्च ये च प्रतिगृह्णन्ति तेषां विहैव समागमः निलयश्च अन्वक्ष दृश्यते। अदृष्टस्तु परस्तमापि मनुष्या तदतां दानफलेन संयोगं पश्यन्तः प्रमाणज्ञतया प्रशंसन्ति, तच्च कर्मफलेन संयोगं तर्हि कर्मफलविधानज्ञे प्रशासदरि असति न स्यात्। अत्यन्तं मुख्यं भवति। किं वदति परमात्मा अस्ति इति अनेन प्रकारेण अपि अवगतं। किं लोके इदं पश्यन्तु, लोके केचन गो हिरण्यादि दानं कुर्वन्ति खलु। हिरण्यदानं सुवर्णदानं स्वार्थभ्रंशो कथा इति न्यायमनुसृत्य स्वार्थभ्रंशो कथा इति न्यायमनुसृत्य लोके दानं कुर्वन्ति खलु। दानं यद् दीयते तद् अत्यन्तं अत्यन्तं नीचं खलु। स्वार्थभ्रंशो हि मूर्खता। स्वकीयं वस्तु यः विस्मरति तस्य मूर्खता खलु। यदा वयं इतः निर्गच्छामः, पुस्तकम् अत्रैव त्यक्त्वा गम्यते चेत् अध्यापकः आगत्य किं करोति? पुस्तकं विस्मृत्य दानं कृतवान् इति स्वार्थवस्तु स्वकीयवस्तु किमर्थं त्यजसि इति निन्दयति खलु। सम्यक् नास्ति चेत् स्वकीयं वस्तु किमर्थं त्यजति इति निन्दयन्ति। अत्रैव अस्माकं अत्यन्तं श्रेष्ठः दानं कुर्वन्ति। किं रहस्यम्? स्वार्थभ्रंशो हि मूर्खता। स्वस्य अर्थः यः अस्ति तस्य भ्रंशः यः अस्ति नाशः मूर्खता खलु। अतः परन्तु विवेकिनः ये सन्ति, विवेकवन्तः ते ये दानं कुर्वन्ति तान् अत्यन्तं स्तुवन्ति। भवता वस्तु विस्मर्यते चेत् ते एव विवेकिनः निन्दयन्ति, भवता दानं क्रियते चेत् ते एव विवेकिनः स्तुवन्ति। किमर्थम्? प्रमाणज्ञाः सामान्याः न स्तुवन्ति दानं क्रियते चेत्, प्रमाणज्ञाः विवेकवन्तः स्तुवन्ति मनुष्याः। यदि धनं दत्तवन्तः, यदि पश्यन्तु, किमर्थं प्रशंसि? येन धनं दत्तं, धनं प्रदत्तं धनम् अस्माकं पुरतः एव नश्यति। येन धनं दत्तं सोऽपि अस्माकं पुरतः एव नश्यति। यः प्रतिगृहीतवान् सोऽपि अस्माकं पुरतः एव नश्यति। येन धनं प्रतिगृहीतं तद्धनमपि नष्टम् अस्ति। किमपि न शाश्वतं नास्ति। किमर्थं प्रशंसन्ति? इदं कार्यं योग्यं। यदा दानं दत्तं तदा प्रतिगृहीता नष्टः, यः दत्तवान् सोऽपि नष्टः, यद् धनं दत्तं तदपि नष्टं चेत् अत्र प्रशंसार्थं किं वस्तु अवशिष्टमस्ति? किमपि नावशिष्टं खलु। तदपि सामान्याः प्रशंसन्ते। के प्रशंसन्ति? अत्यन्तं विद्वांसः। अनेन किं ज्ञायते? दानेन यत् फलं जायते दृष्टं फलं नास्ति, अदृष्टं फलं वर्तते इति निश्चितम्। यदि दानेन किमपि दृष्टं फलं न जायते, दानेन सर्वदा अदृष्टमेव फलं जायते इति निश्चितम्। दानफलस्य लाभः कः इत्युक्तौ परलोकगमनं। परलोको नाम जन्मान्तरम्। अदृष्टवशात् यावदृष्टं कृतं तावद् फलेन तावत् पुण्यलोकानि लभ्यन्ते। हिरण्यादीन् प्रयच्छतः स्वात्मपीडां कुर्वतोऽपि
स्वकीयं रघुमहाराजः स्वकीयं सर्वस्वं दत्तवान्, हरिश्चन्द्रः सर्वस्वं दत्तवान्, स्वात्मपीडामपि कृतवान् दानविषयार्थं खलु। स्वात्मपीडां कुर्वतोपि प्रमाणज्ञाः मनुष्याः प्रशंसन्ति। तच्च तत्र यच्च दीयते धनं, ये च ददति मनुष्यः, ये च प्रतिगृह्णन्ति, तेष इहैव समागमः निलयश्च अन्वक्षो दृश्यते। समागमः नाम तेषां मेलनम्, अनन्तरं तेषां मृत्युः अत्रैव प्रत्यक्षं दृश्यते। अतः अदृष्टस्तु परस्समागमः तथापि मनुष्याः ददतां दानफलेन संयोगं पश्यन्तः प्रमाज्ञतया प्रशंसन्ति। तच्च कर्मफलेन संयोगचयितरि कर्तुः कर्मफलविधानज्ञे प्रशासतरि असति न स्यात्। पश्यन्तु, अदृष्टं मया कृतं त्वत्कृते 100 रूप्यकं दत्तम्, अहमपि किञ्चित् कालानन्तरं नास्मि, भवानपि किञ्चित् कालानन्तरं नास्ति, परन्तु मया दत्तस्य 100स्य फलं मया अनुभूयते भोः अग्रिमजन्मनि। मया 100 दत्तमिति ममापि स्मरणं नास्ति, अहम् अग्रिमजन्मनि नास्मि। मया त्वत्कृते दत्तमिति भवानपि न जानाति, भवान् नास्ति, तदेव धनमपि नास्ति, परन्तु तस्य अनुभवम् अदृष्टरूपं फलम् अग्रिमजन्मनि अहम् अनुभवन्नस्मि इति पण्डिताः वदन्ति। इदं कथं सङ्गच्छते? इदं सर्वं ज्ञात्वा कश्चित् नियन्ता कार्यं करोति। मया 100 दत्तम्, अनेन बिल्वेशेन अस्मै 100 रूप्यकं दत्तम्, अतः अस्मै प्रत्यर्पणीयम् इति एकः जानाति, तदेव दत्तं मह्यं लभ्यते इति कृत्वा दानक्रियया अपि दानं कुरु इति बुद्ध्यापि परमात्मा अस्ति इति ज्ञायते। अक्षरः रमणीयमस्ति खलु। दानः वस्तुतः स्वकीयं वस्तु न नाशनीयं, परन्तु इदं स्वकीयं वस्तु नाशय इति वदन्ति। दानं कुरु अत्र दानं क्रियते, किमपि प्रयोजनं न दृश्यते। यत्र दृष्टं प्रयोजनमस्ति तत्र अन्या कथा, अदृष्टं प्रयोजनम् अस्ति। तत्र तु मया 100 रूप्यकं दत्तं, 100 रूप्यकं मया 100 रूप्यकं तस्य फलम् अनुभोक्तव्यम् इति कः जानाति? अहं जाने, सोऽपि जानाति, धनमपि न जानाति। अतः एव, परन्तु तस्य फलं तु अनुभूयते। तदेव अदृष्टस्तु परस्तमागमः तथापि मनुष्याः ददतां दानफलेन संयोगं पश्यन्तः प्रमाणज्ञतया प्रशंसन्ति। तच्च कर्मफलेन संयोजयितरि कर्तुः कर्मफल विभागज्ञे प्रशासतरि असति न स्यात्। दानक्रियायाः प्रत्यक्षविनाशित्वात् तस्मादस्ति दानकर्तॄणां फलेन संयोजनं अपूर्वमिति चेत् न। इतः परं मीमांसा विचारः अपूर्वमिति चेत् न तत्सद्भावे प्रमाणानुपपत्ते। अपूर्वे प्रमाणं मीमांसकाः वदन्ति तदर्थम् ईश्वरो नापेक्षते। अयं यदा यज्ञं करोति यज्ञेन अपूर्वं किञ्चित् उत्पद्यते, तदपूर्वमेव फलं ददाति, ईश्वरः फलं न ददाति इति चेत् अपूर्वे प्रमाणं नास्ति। ईश्वरे श्रुतिरूपं प्रमाणं यथा वर्तते, अत्र पूर्वं कर्मफलेन संयोजयितरि कर्तुः कर्मफल विभागज्ञे, अस्य अर्थः न। कर्मफलेन इदानीं मया कर्म कृतम्, आम्, अस्य कर्मणः इदं फलम् इति योजकः अपेक्षते। आमाम्, अस्य फलस्य इदं फलम् इति योजकः अहं न भवामि, कुतः अहं नास्मि एव। शरीरं यः प्रतिगृहीतवान् सः न भवितुमर्हति, सोऽपि नष्टः। इदानीम् अस्य कर्मणः इदं फलमिति संयोक्ता कः? संयुक्ता कः? अक्षरः। तदेव उक्तं संयोग कर्मफल सः कीदृशो भवेत्? इदं कर्म अस्य कर्मणः इदं फलम्, इदं कर्म अनेन कृतम्, अनेन कृतमिति कृत्वा अस्य एतादृशं फलं दातव्यम् इति यः विधिं जानाति स एव खलु इदं सर्वं कर्तुमर्हति। आमाम्, तदेव अक्षरमित्युच्यते। अतः अनेन अत्र किं वक्तुम् इच्छति? यतः लोके दानक्रिया प्रसिद्धा तेनैव ज्ञायते परमात्मा अस्ति इति।
पृष्ठताडने दन्तभङ्गः न अयम् दानक्रियया परमात्मा अस्ति इति अवबुध्यते भोः इदं विचित्रम् अवलोक अपूर्वमिति चेत् न तत् साधारणानुभवम् प्रशास्त्रमपि प्रमाणं नास्ति इति चेत् तात्पर्यस्य सिद्धत्वम् ईश्वरेऽपि प्रमाणं नास्ति ब्रूहि मा ब्रूहि ईश्वरे श्रुतिप्रमाणं तु वर्तते एव अवलोकामहि आगमस्य किञ्चान्यत् अपूर्वकल्पनाय अर्थापत्तेः क्षयः अन्यथैव उपपत्तेः सेवाफलस्य सेव्या प्राप्तिदर्शना पश्यतु मीमांसकः ये प्रश्नं करोति अपूर्वमेव फलं ददाति ईश्वरः फलं ददाति कुतः अपूर्वे प्रमाणम् ईश्वरे प्रमाणं नास्ति ईश्वरे आगमप्रमाणं नास्ति कुतः तद्यपि श्रुतिवाक्यानि कार्यकर्तव्यबोधकान्येव न तु सिद्धपराणि सिद्धपरवस्तुप्रतिपादने वेदवाक्यानां सामर्थ्यं नास्ति इति वदसि चेत् वक्तुं न शक्यते तत्तु समन्वयादिति चतुस्सूत्रीग्रन्थेन इदं भाष्यकारैः सुनिश्चितं सिद्धपरवाक्यमपि वेदान्तवाक्यानामपि प्रामाण्यं वर्तते इति व्यवस्था इति कृत्वा सिद्धपरं ब्रह्मपरमोदकमपि वाक्यं प्रमाणं किञ्च अर्थापत्ति अपूर्वं कल्पनीयं चेत् केन प्रमाणेन कल्पनीयं चेत् इत्युक्ते भवता अर्थापत्त्या कल्प्यते यतः श्रुतिः साध्यसाधनतां वदति ज्योतिष्ठोमेन स्वर्गकामो यजेत इति ज्योतिष्ठो वस्तु क्षणभ्यां किञ्चित् यागक्रिया तु क्षणाभ्यन्तरे नष्टायाः यागक्रियायाः स्वर्गसाधनत्वं न सम्भवति इति कृत्वा यतः श्रुत्यां प्रमाणभूतया याग स्वर्गयोः कार्यकारणभावो बोधितः तेन प्रमाणे तदन्यथानुपपत्त्या अर्थापत्तिप्रमाणेन मध्ये अपूर्वं कल्प्यते इत्युक्तम् परन्तु अर्थापत्तिः अनुपत्तावेव अर्थापत्तिः कार्यं करोति लोके अहं राज्ञः सेवां करोमि यदा मम फलं कः ददाति राजैव ददाति इति लोकप्रसिद्धिरस्ति अहं राज्ञः सेवां करोमि राज्ञः सेवाकरणेन मम अपूर्वम् उत्पद्यते अपूर्वोत्पत्त्या मम फलञ्जायते कोऽपि न चिन्तयति इति कृत्वा तद्वदेव अन्यथानुपत्त्या अत्र ईश्वरः यतः यागस्वर्गयोः साध्यसाधनतां वदति तेनैव गतार्थम् तेनैव तत्र ईश्वरं स्वीकृत्य अर्थापत्तिरपि कार्यं न करोति अर्थापत्तिः अनुभवत्तो खलु इदानीं सेव्यसेवकभावस्थले सेव्यस्य प्रयोजनं सेवकस्य प्रयोजनं सेव्य एव ददाति इति निश्चितमिति कृत्वा अत्र फलदात् ज्योतिष्यागस्वर्ग साध्यसाधनभावकल्पनेन ईश्वरः सिद्ध्यत्येव कुतः यागः क्षणिकः नष्टः परन्तु फलं लभ्यते अस्य यागस्य फलज्ञाता कश्चन वर्तते अत एव लोके तथैव अहं राज्ञः सेवां कृतवान् राज्ञः सेवां 5 निमेषपर्यन्तमेव कृतवान् सः मासानन्तरमपि स्मरति स्मृत्वा अहं मासानन्तरमपि न विस्मरति यतः माम् आहूय अनन्तरं किञ्चित् धनं ददाति एवम् अहं खलु परमात्मा इदं सर्वं स्मरति जानाति सः अत्र सर्वस्य फलस्य दाता इत्येव वक्तव्यम् अत्र स्थापयामः वा आचार्य ओम शांति शांति शांतिः हरि ओम तत्सत् श्री रामकृष्णार्पणमस्तु स्थापकाय च धर्मस्य
सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।